नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाताभ्यां सङ्गे जनकजननी मज्जगदिदम्। गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः। सनीडे यच्छायाचूर्णसबलं चन्द्रसकलं धनुःसौनासीरं किमति न निबध्नाति दिशनाम्। तुनोतु ध्वान्तं नः तुलितदलितेन्दीवरवनं घनस्निग्धलक्ष्णं चिकुरनिकुरुम्बं तव शिवे। यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमधनवाटी विटपिनाम्। तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः। वहन्ती सिन्धूरं प्रबलकबरी भारतिमिर दिशां वृन्दैर्बन्धीकृतमिव नवीनार्ककिरणम्। कराळैः स्वाभाव्यात् अलिकलपसस्त्रीभिरलकैः परीतं ते भद्रं परिहसति पङ्केरुहरुचिम्। तरस्मेरे यस्मिन् दसनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिह। ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रसकलम्। विपर्यासन्यासात् उभयमपि सम्भूय च मिदः सुधालेपस्यूतिः परिणमति रागाहिमकरः। भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां द्रुतगुणम्। धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे। अहसूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजति रजनी नायकतया। तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समादत्ते सन्ध्यां दिवसनिशयोरन्तरचरे। विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधाराधार किमपि मधुरा भोगवतिका। अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते। कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम्। अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अळिकलनयनं किञ्चिदरुणम्।